वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला पक्षतः सर्वेषां सर्वासां च कृते स्वागतं सुस्वागतं च विनिवेदयामि। अहं प्रोफेसर किशोरचंद्र पाढ़ी। इदं त्रयोदशपत्रं पाठ्यग्रन्थः लघुशब्देन्दुशेखरः प्रकरणं भवति कारकप्रकरणं। कारकप्रकरणस्य कर्मप्रवचनीयाः इति अधिकारसूत्रं समाश्रित्य चर्चा करिष्यते। पाठस्य मुख्यांशाः भवन्ति कर्मप्रवचनीयशब्दस्य अर्थविचारः, अस्य अधिकारस्य किं फलम् एवं कर्म प्रवचनीय संज्ञायाः फलं। जप इत्यत्र तृतीया स्यात् इति शंका, तस्याः समाधानं। विप्सार्थे प्रति इत्यादीनां कर्म प्रवचनीय संज्ञा व्यर्था इति शंका, समाधानं च। नागेशमते भाष्य प्रमाणम्। आदौ उपक्रमः। कर्म प्रवचनीयाः इति संज्ञासूत्रम् अधिकारसूत्रं च अनुर्लक्षणे इति सूत्रात् आरभ्य विभाषा कृञि इति सूत्रं यावत् अस्य सूत्रस्य अधिकारः प्रचलति। अस्मिन् अधिकारे 15 सूत्राणि सन्ति। यं कर्म प्रवचनीय संज्ञा भवति अन्वर्थ संज्ञा, महती संज्ञा भवति। जा महती संज्ञा सा अन्वर्थ संज्ञा। कर्म क्रियां प्रोक्तवन्तः कथितवन्तः इति कर्म प्रवचनीय। कर्म प्रवच धातु भूते कर्तरि अनियर प्रत्यय भवति। अतिक्रांतं क्रियागत संबंधम कर्म प्रवचनीयः द्योतयति। संप्रति क्रियां न वदति परंतु अप्रयुज्यमानस्य क्रियां द्योतयति। यथा जपम अनुप्रावर्षत्, जपम अनु निशम्य प्रावर्षत्। अत्र निशम्य क्रियायाः लोपो जातः। अत्र अप्रयुज्यमानां श्रवण क्रियाम् अनुः कथयति। जप क्रिया कारणं लक्षणं, वर्षा क्रिया कार्यं लक्ष्यम्। अतः अनुशब्दः क्रियां प्रोक्तवन्तः अनुना लक्ष्य लक्षण भावं सूचयति। अनुभूयते सुखम इत्यत्र अनु इत्यस्य क्रियार्थ नास्ति। वर्तमान काले क्रिया न प्रतिपादयन्ति। तैव कर्म प्रवचनीय संज्ञां लभन्ते। कर्म प्रवचनीयः स्वरूपतः उपसर्गयुक्तः निपाततुल्यः, परन्तु उपसर्ग भिन्नः कर्म प्रवचनीयः उपसर्गवत् क्रियायाः प्राक् प्रवर्तते। धातु उपसर्गयोः संहिता नित्या, परन्तु कर्म प्रवचनीये संहिता अनिवार्या न भवति। स्वतंत्र प्रयोगोपि भवितुम् अर्हति। कर्म प्रवचनीय योगे द्वितीया पंचमी सप्तमी च विधीयन्ते। कर्म प्रवचनीय संज्ञा उपसर्ग संज्ञां गति संज्ञां च बाधते। उपसर्गः वर्तमान क्रियागत विशेषणं द्योतयति। कर्म प्रवचनीयः वर्तमान क्रियायाः द्योतको न भवति। पाणिनिना 11 कर्म प्रवचनीयाः परिगणिताः। अनु
उप अप परि आंग प्रति अभि अधि शु अति अपि इति एकादश कर्म प्रवचनीयाः पाणिनिना प्रोक्ता। द्वाविंशति अर्थानां संबंधः कल्पितः पाणिनिना हेतुलक्ष्य हेतुः लक्षणं सहार्थं हीनता आधिक्यं वर्णनं मर्यादावचनं लक्षणं इत्थं भूताख्यानं भागः विप्सा प्रतिनिधिः प्रतिदानम् आनर्थक्यं पूजा अतिक्रमणं पदार्थः संभावना अन्ववसर्ग गरः समुच्चयः स्वाम्य अधिकारः। अतएव भर्तृहरिणा उच्यते क्रियायाः द्योतको नायं संबंधस्य नवाचकः नापि क्रियापदापेक्षी संबंधस्य तु द्योतकः। कर्म प्रवचनीय संज्ञा विधायकानि सूत्राणि भवन्ति। अनुर्लक्षणे तृतीयार्थे हीने उपोधिके च लक्षणथं भूताख्यान भाग विप्सासु प्रतिपर्यनवः अभिरभागे अधिपरि अनर्थकौ सुः पूजायाम् अतिरति क्रमेण च अपि हि पदार्थ संभावना अन्ववसर्ग गरः समुच्चयेषु। एतैः दशभिः सूत्रैः कर्म प्रवचनीय संज्ञा विधाने द्वितीया विभक्तिर्भवति। अपपरि वर्जने आंग मर्यादावचने प्रतिः प्रतिनिधि प्रतिदानयोः एतैः त्रिभिः सूत्रैः कर्म प्रवचनीय संज्ञा विधाने पंचमी विभक्तिर्भवति। अधिरीश्वरे विभाषाकृञि एतेन सूत्रद्वयेन कर्म प्रवचनीय संज्ञा विधाने सप्तमी विभक्ति ही भवति। आदौ अनुर्लक्षणे इति सूत्र विषय विचारः करिष्यते। अनोः प्रथमान्तं लक्षणे सप्तम्यन्तं कर्म प्रवचनीयः इत्यस्य अधिकारो वर्तते। लक्षणम् इति भावप्रधान निर्देशः लक्ष्य लक्षण भाव रूपे संबंधे द्योत्ये अनुः कर्म प्रवचनीय संज्ञा स्यात् इति सूत्रार्थः। अनुः संज्ञे कर्म प्रवचनीयः संज्ञा। अनु इत्यस्य कर्म प्रवचनीय संज्ञा भवति निपात संज्ञा अपि भवति। फलस्वरूपं स्वरादि निपातम् अव्ययम् इति सूत्रेण अव्यय संज्ञायाः सुप्लुक् भवति। गति उपसर्ग संज्ञयोः अपवादभूता कर्म प्रवचनीय संज्ञा। अतः कर्म प्रवचनीय संज्ञा गति संज्ञाम् उपसर्ग संज्ञां च बाधते। लक्ष्य लक्षण भावस्य क्रिया संबंधित्वात् गति उपसर्ग संज्ञयोः प्राप्तिर्भवति। गति संज्ञायाः अभावेन अध्यागच्छति इत्यादौ गतिर्गतौ सूत्रेण निघातस्वरो न भवति। सूत्रस्य उदाहरणम् उपस्थाप्यते। सूत्रस्य अस्य उदाहरणं पर्जन्यो जपम् अनुप्रावर्षत्। जप शब्द घटक द्वितीयायाः लक्ष्य लक्षण भाव संबंधः अर्थः। वर्षण कालः लक्ष्यः जप कालः लक्षणम्। द्वितीयार्थो लक्ष्य लक्षण भावः संबंधो हेतुश्च अनुना द्युत्यते। वर्षण काल ज्ञान जनकं जप काल ज्ञानं तद विषयो जपः इति अर्थः। जप ज्ञानेन काल विशिष्टा वृष्टिः ज्ञाप्यते। अनेन जपः हेतुः भवति लक्षणम् अपि। अतः हेतुभूत जपोपलक्षितं
वर्षणम इति अर्थः दर्शितः दीक्षितेन। जपः इत्यस्य कर्म संज्ञायां कर्म प्रवचनीय युक्ते द्वितीया इति सूत्रेण द्वितीया प्राप्नोति। हेतौ इति सूत्रेण तृतीया अपि प्राप्नोति। जप इत्यत्र तृतीया स्यात् इति शंका। जप इत्यत्र द्वितीया विभक्ति प्राप्नोति, तृतीया अपि प्राप्नोति। जपम अनुसिंचति इत्यत्र कर्म प्रवचनीय संज्ञा चरितार्थ। धनेन कुलम इत्यत्र हेतु तृतीया चरितार्थ। एवंच जपम अनुप्रावर्षत् इत्यत्र उभयोः सन्निवेशः। उभयोः नाम कर्म प्रवचनीय संज्ञा हेतु अनयोः सन्निवेश। अतः तुल्य बल विरोधात् विप्रतिषेधे परम कार्यम इति परिभाषया परत्वात् तृतीया स्यात् इति शंका उदेति। अत्र समाधानं क्रियते। लक्षणेत्थं भूताख्यान भाग विप्सासु प्रतिपर्य नवः इति सूत्रेण अनुशब्दस्य कर्म संज्ञा सिद्धे पुनः लक्षण रूपार्थे अनुर्लक्षणे इति सूत्रेण कर्म संज्ञा विधानम व्यर्थम स्यात्। पुनः कर्म संज्ञा विधान सामर्थ्यात् परापि तृतीया अनेन बाध्यते। अतः जप शब्दात् द्वितीया एव कर्म प्रवचनीयः संज्ञा भवति, तृतीया विभक्तिश्च भवति। अतः कर्म प्रवचनीय संज्ञया विजातीय तृतीया विभक्तेः बाधः कथं संभवति इति शंका उदेति। वस्तुतः कर्म प्रवचनीय संज्ञया तृतीयान्तस्य बाधो न भवति, अपितु कर्म प्रवचनीय युक्त द्वितीया विभक्त्या तृतीया विभक्तेः बाधो भवति। द्वितीयं सूत्रं भवति तृतीयार्थे। अधुना तद् विषये चर्चा उपस्थाप्यते। तृतीयायाः अर्थः तृतीयार्थः। तस्मिन् तृतीयार्थे षष्ठी तत्पुरुष समासः एकपदात्मकं सूत्रमिदं कर्म प्रवचनीयाः इत्यस्य अधिकारो वर्तते। अनुर्लक्षणे इति सूत्रात् अनु इति अनुवर्तते। सह युक्ते अप्रधाने इति सूत्रेण सहयोगे तृतीया विभक्तिः विधीयते। तृतीयार्थे इत्यत्र तृतीया पदेन तन्निमित्त शब्दः सहयुक्तः इति सूत्रोपात्तः सह शब्देन लक्षणया बोध्यते। सह शब्दः साहित्यार्थकः तथा च साहित्य रूप संबंधे द्योत्वे अनुशब्दस्य कर्म प्रवचनीय संज्ञा भवति इति सूत्रार्थः। सूत्रस्य उदाहरणं प्रस्तूयते। अस्य उदाहरणं नदीम् अन्ववशिता शेना अवपूर्वकात् बंधनार्थकात् शिय धातुः कर्तरी अक्तप्रत्यये अवशित शब्दः निष्पन्नः। सेना शब्दस्य विशेषत्वात् स्त्रीलिंगे अवशिता इति रूपम्। नद्या सह संबंधा सेना इति अर्थः। अत्र प्राप्तां षष्ठीं प्रबाध्य द्वितीया विधान सामर्थ्यात् अत्र द्वितीया विभक्तेः संबंध रूप अर्थः स्वीक्रियते। सच संबंधः साहित्य रूप अनुना द्युत्यते। तदनन्तरम्
अपरं सूत्रं भवति हीने इति। तस्य सूत्रस्य अर्थः विविच्यते। सप्तम्यन्तम् एकपदं सूत्रं कर्म प्रवचनीयः इति अधिकारो वर्तते। अनुर्लक्षण इति सूत्रात् अनुपदम् अनुवर्तते। हीने द्योत्वे अनुः कर्म प्रवचनीय संज्ञा भवति। उदाहरणं यथा अनु हरिं सुराः, अत्र हरिः उत्कृष्टः, सुराः हीनाः। अनुशब्दः हीनार्थकस्य द्योतकः। किम् अपेक्षया हीनत्वम् अनुना द्योत्यते? यत्र अनुशब्दस्य कर्मसंज्ञा इति जिज्ञासायाम् अनु हरिं सुरा इति उदाहृतम्। हर्यपेक्षया हीनत्वं सुराणाम् इति उत्कृष्टत्वात् हरेरेव द्वितीया भवति। तदनन्तरम् अपरं सूत्रं भवति उपोधिके च। उपः प्रथमान्तम्, अधिके सप्तम्यन्तम् च अव्ययपदम्। कर्म प्रवचनीयः इति अधिकारो वर्तते। अत्र च पदेन पूर्वसूत्रात् हीनपदस्य अनुकर्षणं भवति। अधिके हीने च द्योत्वे उप इति अव्ययं कर्म प्रवचनीय संज्ञकं भवति इति सूत्रार्थः। अधिक शब्द योगे यस्मात् अधिकं यस्य च ईश्वर वचनं तत्र सप्तमी इति सूत्रेण उपखार्यां द्रोणः इति सप्तमी विहिता। हीने इत्यस्य उदाहरणं भवति उपहरिं सुराः। उप इति अव्ययेन हीनत्वद्योतनत्वात् उत्कृष्टवाचकात् हरि इत्यस्मात् द्वितीया विभक्तिः। अधिकार्थे सप्तमी, हीनार्थे द्वितीया भवति। तदनन्तरम् अपरं सूत्रं भवति लक्षण इत्थं भूताख्यान भाग विप्सासु प्रतिपर्य नवः इति। अस्य सूत्रस्य चर्चा क्रियते। ज्ञानजन्य ज्ञान विषयत्वं लक्षणत्वं किंचित प्रकारक प्राप्तः इत्थं भूतः स आख्यायते अनेन इति इत्थं भूताख्यानम् प्रकार विशेष निरूपकम् इत्यर्थः। लक्षणं च इत्थं भूताख्यानं च भागश्च विप्सा च इति द्वंद्व समासे लक्षणत्थं भूताख्यान भाग विप्सायाः तासु लक्षणत्थं भूताख्यान भाग विप्सासु इति प्रतिश्च परिश्च अनुश्च इति विग्रहे इतरेतरजोग द्वंद्वे प्रतिपर्य नवः इति। कर्म प्रवचनीयः इति अधिकारो वर्तते। भागो अस्य अस्ति इति विग्रहे अर्थादि अजन्तेन तत् स्वामी उच्यते। अर्थात भाग शब्दः भागवान इत्यर्थः। क्रिया साकल्येन संबंधुम इच्छा विप्सा। पूर्वोक्तेषु अर्थेषु विषयभूतेषु प्रत्यादयः कर्म प्रवचनीय संज्ञकाः स्युः इति सूत्रार्थः प्रदर्शितः नागेशेन। लक्षण इत्यस्य उदाहरणं भवति वृक्षं प्रति पर्यनुवा विद्योतते विद्युत् इति। वृक्ष संबंधी विद्योतनम् अर्थः। संबंधश्च लक्ष्य लक्षण भाव संबंधः तस्य द्योतकाः प्रत्यादयः। अत्र वृक्षः विद्योतनस्य लक्षणम्
लक्ष्यते कार्यं प्रकटीक्रियते अनेन इति लक्षणं ज्ञापकं बोधकम् इति। विद्युत् भवति लक्षणं, वृक्षस्य दर्शनेन विद्युत् ज्ञानं भवति इति लक्ष्य लक्षण भाव संबंधः उपकल्पितः। अत्र लक्षणस्थं भूताख्यान इति सूत्रेण वृक्ष शब्दस्य द्वितीया भवति। इत्थं भूताख्यान इत्यस्य उदाहरणं भवति भक्तो विष्णुं प्रति परि अनुवा। भक्ति ही अस्य अस्ति इति भक्तः, भक्तः विष्णु भक्त्या युक्तः इति अर्थः। भक्ति रूप विशेष विधेः प्राप्तत्वात् भक्तः भवति इत्थं भूतः। विष्णु भक्तयोः विषय विषयी भाव संबंधः तस्य द्योतकाः प्रत्यादयः। अतः अनेन सूत्रेण प्रतीत्यस्य कर्म प्रवचनीय संज्ञा भवति। तथा च कर्म प्रवचनीय द्वितीय संबंध प्रतियोगी वाचकात् विष्णु पदात् द्वितीया विभक्ति ही। भागे इत्यस्य उदाहरणं लक्ष्मीः हरिं प्रति परि अनुवा। भागः अंशः, लक्ष्मीरूपस्य भागस्य हरिणा सह स्वस्वामी भावः संबंधः तस्य द्योतकाः प्रत्यादयः। तेन लक्ष्मी निरूपणीत स्वसत्व रूप स्वामित्वं हरौ वर्तते। अतः प्रतीत्यादीनां कर्म प्रवचनीय संज्ञायां हरिशब्दात् द्वितीया विभक्ति विधीयते अनेन सूत्रेण। विप्सायाः उदाहरणं भवति वृक्षं वृक्षं प्रति परि अनुवसिंचति। व्याप्तिः पूर्णता अर्थः विप्सायाः पूर्णरूपेण विप्सति इच्छति इति वा विप्सा। अनेन अभिव्याप्तिः सूचिता। इह विप्सा निर्वचनेन द्योत्यते। नित्य विप्सयोः इति सूत्रेण वृक्षस्य द्वित्वं यद्यपि निर्वचना द्वारा विप्सा उक्ता भवति तथापि संबंध निर्णायकत्वेन प्रतीत्यादीनां कर्मत्वम्। विप्सार्थे प्रतीत्यादीनां कर्म प्रवचनीय संज्ञा व्यर्था इति शंका आगच्छति। वृक्षं भवति सिंचति क्रियायाः कर्म। अतः वृक्ष प्रातिपदिकात् कर्मणि द्वितीया इति सूत्रेण द्वितीया विभक्ति भवति। तथा च प्रतीत्यस्य कर्म प्रवचनीय संज्ञां विधाय द्वितीया विधानं व्यर्थम् इति शंका। अधुना समाधानं क्रियते। प्राचीनानां वैयाकरणानां मते वृक्षम् इत्यत्र कर्मणि द्वितीया इति द्वितीया सिद्ध्यति। परन्तु कर्म प्रवचनीय संज्ञा विधाने उपसर्ग संज्ञायाः बाधो जातः। अतः उपसर्गात् सुनोति सुबति इति सूत्रेण प्राप्तस्य सत्वस्य वारणं संभवति। एवं च सिंचति इत्यत्र सकारस्य सत्वादेशो वारितः। अत्र विषये नागेशस्य मतं विविच्यते। नागेशस्य मते वृक्षादीनां कर्मत्वेन अविवक्षायां प्राप्त द्वितीया विधानार्थं कर्म प्रवचनीय संज्ञा विहिता। एवं च कर्म प्रवचनीय योगे द्वितीया स्यात्। यदि कर्मणि द्वितीया स्यात् तदा प्रतीना सामर्थ्याभावात् वृक्षं वृक्षं प्रतीति विग्रहे
प्रतिवृक्षम इति समासो न स्यात्। एवं च प्रत्यादेः क्रिया विशेषकत्वे अन्वर्थ स्वीकारे कर्म प्रवचनीय संज्ञा एव न स्यात्। नागेश मते भाष्य प्रमाणं प्रस्तूयते। भाष्ये तु किमर्थं पुनरिदम् उच्यते न च उपसर्ग संज्ञा विधानार्थं क्रिया योग भावात् इति उक्त्वा द्वितीयार्थम इति सिद्धान्तितम्। अतएव प्रत्यर्थम शब्द निवेशः इत्यादौ अर्थस्य निवेशन क्रिया निरूपिताधिकरणत्वेपि अर्थम अर्थम प्रतीति विग्रहो भाष्ये प्रदर्शितः। वृत्ति विषये प्रत्येह एव विप्सार्थस्य द्योतकः। कर्म प्रवचनीयस्य क्रिया योगाभावात् स्वतः उपसर्ग संज्ञा न प्राप्नोति। उपसर्ग संज्ञायाः वादः न कर्म प्रवचनीय संज्ञायाः फलम् अपितु द्वितीयाविधानं मुख्यं फलम् इति निष्कर्षः। तदनन्तरम् अपरं सूत्रं भवति अभिरभागे। अत्र निषेध प्रतियोगी भाग शब्दो अर्षादि अजंता तेन भागवत भिन्नार्थे लक्षणादौ अभेः कर्म प्रवचनीय संज्ञा भवति। उदाहरणं यथा हरिम् अभिवर्तते। अत्र भक्तः इति पदम् अध्याह्रियते। भक्तः क्व वर्तते इति प्रश्ने हरिम् अभिवर्तते इति उदरम्। हरिः लक्षणं भक्तः लक्ष्यम् अर्थप्रकाशकः अभिशब्दः। अत्र अभिरभागे इति सूत्रेण कर्म प्रवचनीयः संजातः। तस्य योगे हरिमिति द्वितीया। इत्थं भूताख्याने इत्यस्य उदाहरणं भक्तो हरिम् अभि। विप्सयाः उदाहरणं देवं देवम् अभिषिञ्चति। अभागे किं यदत्र ममाभिस्यात् तद्दीयताम् इति। बहूनां द्रव्याणां तण्डुलवस्त्रादिषु संसृष्टं सम्मिलितं तत्र मम अभिस्यात् मम भागः मम अंशः मह्यं दीयताम् इत्यर्थः। अभिस्यात् इत्यत्र अभिशब्दस्य कर्म प्रवचनीय संज्ञा न भवति। अभागे इति निषेधार्थं सत्वं भवति। तदनन्तरम् अपरं सूत्रं भवति अधिपरि अनर्थकौ। अस्य सूत्रार्थः विवेच्यते। अधिः परिश्च इति विग्रहे द्वन्द्व समासे अधिपरि न विद्यते अर्थः ययोः तौ अनर्थकौ बहुव्रीहि समासः। अधिपरि कर्म प्रवचनीय संज्ञौ स्तः इति सूत्रार्थ। भवान् कुतो अध्यागच्छति इति वाक्ये अधिः अनर्थकः। अत्र उपसर्ग बलात् अन्यार्थं न प्रकाशयति। तेन अनर्थकस्य अधिशब्दस्य अनेन सूत्रेण कर्म प्रवचनीय संज्ञा भवति। तथैव कुतो पर्यागच्छति इत्यत्र अनर्थकस्य परिशब्दस्य कर्म प्रवचनीय संज्ञा विधीयते। गति उपसर्ग संज्ञा बाधनार्थम अनर्थकयोः अपि अधिपरिशब्दयोः कर्म प्रवचनीय संज्ञा अनेन विधीयते। गति संज्ञायाः अभावात् अधि इत्यस्य गतिर्गतौ सूत्रेण निघातः न भवति। कुतो अध्यागच्छति इत्यत्र अधि इत्यस्य कर्म प्रवचनीय संज्ञा कुतः
इत्यत्र कथम द्वितीया न भवति इति आशंक्य नागेशेन उक्तम कुतः इति अपादाने पंचमी न तु द्वितीया यतोहि कर्म प्रवचनीय द्वितीय संबंध प्रतियोगी रूपस्य कर्म प्रवचनीय दुक्तस्य अभावात् न द्वितीया। तदनन्तरम् अपरं सूत्रं भवति सुः पूजायाम् इति। पूजायां प्रशंसायां गम्यमानायां सुशब्दस्य कर्म प्रवचनीय संज्ञा स्यात् इति सूत्रार्थ। उदाहरणं यथा सुसिक्तं सुस्तुतम् इति। अत्र सेकगत पूज्यत्व द्योतकः सुः सेक स्तुति क्रियागत प्रशंसया कर्तृगत प्रशंसा फलिता। अत्र कर्म प्रवचनीय संज्ञा विधानात् उपसर्ग संज्ञायाः बाधो जातः। तेन सुसिक्तं सुस्तुतम् इत्यादौ सत्वं न भवति। तदनन्तरम् अपरं सूत्रं भवति अतिरतिक्रमणे च। पूर्वसूत्रात् पूजायाम् इति अनुकृष्यते तथा च अतिक्रमणे पूजायां च अतिः कर्म प्रवचनीय संज्ञा स्यात्। उदाहरणं यथा अतिदेवान् कृष्णः कृष्णः देवेभ्यो अधिकः अथवा देवपूज्यः इति अर्थः। उचितात् अधिकानुष्ठानम् अतिक्रमणम्। ततः अपरं सूत्रं भवति अपीः पदार्थ संभावना अन्वसर्गगरः समुच्चयेषु। पदार्थ संभावना अन्वसर्गगरः समुच्चयेषु अर्थेषु द्योत्वेषु अपीः कर्म प्रवचनीय संज्ञो भवति। सर्वः वाच्यः अर्थः पदार्थः। अतः सूत्रे पदार्थग्रहणं व्यर्थम्। सूत्रे पदार्थग्रहण सामर्थ्यात् पदस्य अप्रयुज्यमान पदान्तरस्य अर्थः पदार्थः। तथा च यत् पद प्रयोगं विनापि अपि न तदर्थो द्योत्यते तादृश अपेः कर्म प्रवचनीय संज्ञा भवति इति सूत्रार्थः। पदार्थस्य उदाहरणं सर्पिषोऽपि स्यात्। सर्पिषो बिन्दुरपि स्यात् इति अभिप्रायः। घृतस्य बिन्दुमात्र संभावना रूपस्य अर्थस्य प्रकाशकः अपि शब्दः। क्रियायाः बिन्दुकर्तृकत्वं द्योतयितुम् अपीः प्रयुज्यते। अतः अपीः बिन्दुं प्रति कर्म प्रवचनीयः न तु सर्पिः प्रति। अप्रयुक्तत्वात् बिन्दु शब्दात् द्वितीया न भवति। स्यात् इति संभावनायां लिङ्लकारः उपसंवाद संख्ययोश्च इति वार्तिकेन संभावनावर्थे लिङ्लकारः। आशंकापदस्य अर्थो भवति संभावना। कर्तृदौर्लभ्य प्रयुक्तं दौर्लभ्यं द्योतयन् अपि शब्दः स्यात् इत्यनेन संबध्यते। अस्य वाक्यस्य अयमेव आशयो यत् कर्तृदौर्लभ्यात् भवनक्रियायाः दौर्लभ्यम् एवं च बिन्दु दौर्लभ्य प्रयुक्त दौर्लभ्यस्य द्योतकः अपि शब्दः। सर्पिः अवयव बिन्दु दौर्लभ्यवती बिन्दु कर्त्रिका संभावना विषयिणी सत्ता इति अर्थः। अप्रयुज्यमान पदार्थ रूप बिन्दुः अवयवः बिन्दु निरूपित अवयवी सर्पिः अवयव अवयवी भाव संबंधे सर्पिषः इत्यत्र शेषे षष्ठी इति सूत्रेण षष्ठी बिन्दुना साकं सर्पिषः अन्वयो भवति।
न तु अपिना। अतः सर्पिः शब्दात् न द्वितीया। संभावनस्य उदाहरणम् अपि स्तूयात् विष्टुम्। अवाङ्मानसगोचरं विष्टुम् अपि स्तूयात् इत्यर्थ। अत्र स्तोतुः शक्ति उत्कर्षबोधनात् स्तुति च गुण उत्कर्षबोधन रूपा भवति। अत्र संभावने अलम् इति चेत् सिद्धा प्रयोगे इति सूत्रेण संभावनार्थे लिङ्लकारे क्रियायाः विषयः संभावनम्। संभावनस्य विषयः स्तुतिः, संभावनस्य द्योतकः अपिः। अपि शब्दस्य कर्म प्रवचनीयत्वात् तज्जोगे विष्णु शब्दात् द्वितीया। अत्र उपसर्ग संज्ञायाः बाधात् न सत्वम्। अन्ववसर्गस्य उदाहरणम् उपस्थाप्यते। अन्ववसर्गः नाम कामचारानुज्ञा, अर्थात यथेच्छया कार्यकरणे आज्ञा प्रदानम् अन्ववसर्गः। अस्योदाहरणम् अपि स्तूयि। इच्छया प्रवृत्त्या स्तूहि कुरु न वा इति यथेष्टं तथा कुरु इति अर्थः। अत्र अपि इत्यस्य कर्म प्रवचनीयत्वात् स्तूहि घटक सकारस्य सत्वं न भवति। प्रैषाति सर्ग प्राप्त कालेषु कृत्यश्च इति सूत्रेण स्तूहि इत्यत्र लोट्लकारः। गरहा इत्यस्य उदाहरणं प्रस्तूयते। गरहा नाम निंदा। निंदार्थद्योत्वे अपेः कर्म प्रवचनीय संज्ञा भवति। उदाहरणं यथा दिग्देवदत्तम् अपि स्तूयात् वृषलम् इति। वृषलः निन्द्य जातिः, तस्य स्तुतिः निन्द्या। अस्य अर्थस्य प्रकाशकः अपिः। अत्र अपि इत्यस्य कर्म प्रवचनीयत्वात् स्तूयात् इत्यत्र सकारस्य सत्वं न भवति। दिक्पदं गरह्याः अनुवादकम्। समुच्चयस्य उदाहरणं भवति अपि सिंच अपि स्तूयि। समुच्चयार्थस्य द्योतकः अपिः। अपि द्वयेन मिलितेन समुच्चयोः प्रत्येकं संज्ञायाम् उभयत्र सकारस्य सत्वं न भवति। गरहायां लडपि जातोः इति सूत्रेण प्राप्तं लट्लकारं परत्वात् अंतरंगत्वात् च बाधित्वा संभावनायां लिंग इति वार्तिकेन लिंगलकारः। इत्थं कर्म प्रवचनीय संज्ञा विधायकानि यानि सूत्राणि सन्ति तेषां सूत्राणां विचारः उपस्थापितः, किन्तु सर्वाणि सूत्राणि अत्र न सन्निविष्टानि। येषां द्वितीया विभक्ति भवति तेषां सूत्राणाम् एव विचारः उपस्थापितः अत्र। अधुना पाठ्यांशः उपस्थाप्यते। कर्म प्रवचनीयाः इति अधिकारसूत्रं संज्ञासूत्रं च। अनुर्लक्षण इति सूत्रात् आरभ्य विभाषा कोई सूत्रं यावत् अस्य अधिकारः। अस्य अधिकारे 15 सूत्राणि पठितानि। कर्म प्रवचनीयः इति अन्वर्थ संज्ञा। कर्म क्रियां प्रोक्तवन्तः कथितवन्तः इति कर्म प्रवचनीयाः। कर्मणि उपपदे प्र उपसर्गात् वच धातोः भूते कर्तरि अनियर प्रत्ययः। कर्म प्रवचनीय योगे द्वितीया पंचमी च विधीयेते।
कर्म प्रवचनीय संज्ञा उपसर्ग संज्ञाम गति संज्ञाम च बाधते। जपम अनुप्रावर्षत इत्यत्र लक्ष्य लक्षण भाव संबंध हेतुश्च अनुना द्योत्यते। जपम इत्यत्र हेतौ इति सूत्रेण तृतीया न भवति, यद्यपि परा तृतीया तथापि कर्म संज्ञा विधान सामर्थ्यात् द्वितीया एव। अपि पदार्थ सूत्रे अप्रयुज्यमान पदांतरस्य अर्थः पदार्थः कर्म प्रवचनीय द्योत्य संबंध प्रतियोगी वाचकात् पदात् द्वितीया भवति। कर्म प्रवचनीय संज्ञया उपसर्ग संज्ञायाः बाधात् सत्वं न भवति इति सब।